भक्तजनों, आपका हमारे चैनल दैविक मंत्र पर हार्दिक स्वागत है। प्यारे भक्तों, भगवान सूर्यदेव को संपूर्ण ब्रह्मांड की ऊर्जा, प्रकाश व समृद्धि और सफलता का प्रतीक माना जाता है। पौराणिक शास्त्रों में सूर्यदेव की उपासना या पूजा पाठ को सर्वोत्तम माना गया है, क्योंकि यह न केवल भौतिक सुख समृद्धि प्रदान करता है बल्कि आध्यात्मिक उन्नति को भी बढ़ावा देता है। भक्तजनों, यदि आप अटूट धन लाभ, सफलता और सर्वोच्च मान सम्मान चाहते हैं, तो भगवान सूर्य का यह मंत्र आपके लिए एक शक्तिशाली उपाय हो सकता है। इस मंत्र के प्रभाव से आपके अंदर नेतृत्व क्षमता व आपके व्यक्तित्व में चमक आती है, जिसके कारण आप जीवन के हर क्षेत्र में सफलता हासिल कर सकते हैं। भक्तजनों, इस मंत्र के प्रभाव से आपके पास कभी भी धन की कमी नहीं होगी। आप जितना भी कमाएंगे उसमें ज्यादा से ज्यादा बचत होने लगेगी। भक्तजनों, धन कमाने के लिए जहाँ जहाँ भी जिस भी काम में हाथ आजमाएंगे वहीं से पैसा ही पैसा कमाएंगे। साथ ही भक्तजनों, इस मंत्र के नियमित जाप या श्रवण करने से आपके सफलता के द्वार खुलने लगेंगे। जहाँ एक काम पूरा होगा वहीं दूसरा काम शुरू हो जाएगा। दिन दूनी रात चौगुनी प्रगति होगी। तो प्यारे भक्तों, वीडियो पसंद आए तो दिल से एक लाइक और हमारे चैनल दैविक मंत्र को सब्सक्राइब करना बिल्कुल भी ना भूलिएगा। साथ ही कमेंट बॉक्स में जय सूर्यदेव लिखकर अपनी उपस्थिति अवश्य दिखाएं। तो आइए भक्तजनों, मंत्र इस प्रकार है। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्धं भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं। प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ। आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ आदिदेव नमस्तुभ्यं प्रसिद्ध मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते।